Hari Om Namaste. Fifth day revision of Srimad Bhagavata Mahapuranam, first Skandam, fourth chapter, shlokas from 7 to 33. Katham va pandaveyasya rajarshirmunina saha samvadas samabhuttat yatraisha satvati shrutihi sagodohana matram hi गृहेषु गृहमेधिनाम् अवेक्षते महाभागः तीर्थीकुर्वंस्तदाश्रमम् अभिमन्युसुतं सूत प्राहुर्भागवतोत्तमम् तस्य जन्म महाश्चर्यम् कर्माणि च गृणीहिनः ससम्राट् कस्य वा हेतोः पाण्डूनां मानवर्धनः प्रायोपविष्टो गङ्गायाम् अनाधृत्याधिराट्श्रियम् नमन्ति यत्पादनिकेतमात्मनः शिवाय हानीय धनानि शत्रवः कथं स वीरश्रियमङ्गदुस्त्यजाम् युवैषतोत्स्रष्टुमहो सहासुभिः शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनाः जीवन्ति नात्मार्थमसौ पराश्रयं मुमोच निर्विद्य कुतः कळेवरं तत्सर्वं न समाचक्ष्व पृष्टो यदिह किञ्चन मन्ये त्वां विषये वाचां स्नातमन्यत्र छान्दसात् सूत उवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातः पराशराद्योगी वासव्यां कलया हरेः स कदाचित् सरस्वत्या उपस्पृश्य जलं शुचि विविक्तदेश आसीन उदिते रविमण्डले परावरज्ञस्य ऋषिः कालेनाव्यक्तरंहसा युगधर्मव्यतिकरं प्राप्तं भुवि युगे युगे भौतिकानां च भावानां शक्तिह्रासं च तत्कृतम् अश्रद्धदानान् निस्सत्त्वान् दुर्मेधान् ह्रसितायुषः दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणां यत् दध्यौ हितममोघदृक् चातुर्होत्रं कर्म शुद्धं प्रजानां वीक्ष्य वैदिकं व्यदधात्यज्ञसन्तत्यै वेदमेकं चतुर्विधं ऋग्यजुस्सामाथर्वाख्या वेदाश्चत्वार उद्धृताः इतिहासपुराणञ्च पञ्चमो वेद उच्यते तत्रर्ग्वेदधरः पैलः सामगो जैमिनिः कविः वैशम्पायन एवैको निष्णातो यजुषामुत अथर्वाङ्गिरसामासीत् सुमन्तुर्दारुणो मुनिः इतिहासपुराणानां पिता मे रोमहर्षणः तयेतर्षयो वेदं स्वं स्वं व्यस्यन्ननेकधा शिष्यैः प्रशिष्यैस्तच्छिष्यैः वेदास्ते शाखिनो भवन् तयेव वेदा दुर्मेधैः धार्यन्ते पुरुषैर्यथा एवं चकार भगवान् व्यासः कृपणवत्सलः स्त्रीशूद्रद्विजबन्धूनां त्रयीन श्रुतिगोचरा कर्मश्रेयसि मूढानां श्रेय एवं भवेदिह इति भारतमाख्यानं कृपया मुनिना कृतम् एवं प्रवृत्तस्य सदा भूतानां श्रेयसि द्विजाः सर्वात्मकेनापि यदा नातुष्यद्धृदयं ततः नातिप्रसीदद्धृदयः सरस्वत्यास्तटे शुचौ वितर्कयन् विविक्तस्थ
इदं प्रोवाच धर्मवित् धृतव्रतेन हि मया छन्दांसि गुरवोऽग्नयः मानिता निर्व्यलीकेन गृहीतं चानुशासनम् भारतव्यपदेशेन ह्याम्नायार्थश्च दर्शितः दृश्यते यत्र धर्मादि स्त्रीशूद्रादिभिरप्युत तथापि बत मे दैह्यो ह्यात्मा चैवात्मना विभुः असम्पन्न इव भाति ब्रह्मवर्चस्य सत्तमः किं वा भागवता धर्मा न प्रायेण निरूपिताः प्रियाः परमहंसानां त एव ह्यच्युतप्रियाः तस्यैवं खिलमात्मानं मन्यमानस्य खिद्यतः कृष्णस्य नारदोऽभ्यागात् आश्रमं प्रागुदाहृतं तमभिज्ञाय सहसा प्रत्युत्थायागतं मुनिः पूजयामास विधिवत् नारदं सुरपूजितम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने चतुर्थोऽध्यायः। ॐ श्रीहरये नमः। ॐ श्रीहरये नमः। ॐ श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।